नैवेद्यान्तेनाचन्द्रं समर्पयामि। ओं भूर्भुवस्वः अग्निस्वनारायणाय नमः। ओम जपोरोखेण हरिका देवाजतमदनमदसन्तोस्यासीदाद्याग्रिपुनः भुङ्गे फलं नीलालों पिण्डिकं समर्पयामि। ओं भूर्भुवस्वः। ओम श्री वीणापुष्पधाम्ने सरस्वत्यै नमः। श्री ओम श्री ओम प्रजापतये स्वाहा। इदं प्रजापतये नमः। ओम भुवः स्वाहा। इदं भुवः नमः। ओम वायव्ये स्वाहा। इदं वायव्ये नमः। ओम इष्टदेवता स्वाहा। इष्टदेवता नमः। ओम कुलदेवता स्वाहा। ओम ग्राम देवता स्वाहा। ओम स्नान देवता स्वाहा। ओम सर्वेभ्यो देवेभ्यो स्वाहा। ओम सर्वेभ्यो ब्राह्मणेभ्यो स्वाहा। ओम सिद्धि सहिताय श्री महागणाधिपतये नमः स्वाहा। एतत् कर्मतां देवताभ्यो नमः स्वाहा। एतत् कर्मतां देवीभ्यो नमः स्वाहा। ओम विदेहि देवी कल्याणं विदेहि परमं श्रियं कृपं देहि जयं देहि यशो देहि यशो स्वाहा। सर्वाभानाभिगर्मक्कर धनधान्येषु धान्यता भविष्य प्रसादेन भविष्यति न संशय स्वाहा। ओम विद्यावन्तम लक्ष्मीवन्तं जगत्परो रूपं देहि जयं देहि यशो देहि यशो जहि स्वाहा। ओम विदेहि देवी कल्याणं विदेहि परमं श्रियं रूपं देहि जयं देहि यशो देहि यशो जहि स्वाहा। ओम भूर्भुवस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। ओम सर्वबाधाविघ्नमुक्तं स्वामिता मनुष्यं प्रसादेन भविष्यति न संशय स्वाहा। ओम विदेहि देवी कल्याणं विदेहि परमं श्रियं रूपं देहि जयं देहि यशो देहि यशो जहि स्वाहा।